बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्।
बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्।
बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्।
बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्।
बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्।
बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्।
बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्।
बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम् बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम् बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्